वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं
सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे
दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं
विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्
वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै
संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शूदाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां
चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यं कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं
कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्ति माधवात् वर्णामक्षगुणां शूधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे
वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः शाम्बिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं
सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै शाम्बिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनीं
दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं विद्यां च तुङ्गस्थनीं दिव्यैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां सुधाढ्यां कलशं
विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात् वर्णामक्षगुणां शोधाढ्यां कलशं विद्याञ्च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरै संबिभ्रन्त्यमादवात्
वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे। वाणीं पूर्णनिशाकरज्जलमुखीं कर्पूरकुन्दप्रभां चन्द्रार्धाङ्कितमस्तकां निजवरैः संबिभ्रन्त्यमादवात्। वर्णामक्षगुणां शोधाढ्यां कलशं विद्यां च तुङ्गस्थनिं दीपैराभरणे विभूषिततनुं सिंहादिरूढां भजे।